सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृक्षमोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्ते स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तु ते। रोगानशेषानपहंसि तुष्टा तुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति। सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। अम्मे नारायण देवी नारायण लक्ष्मी नारायण भद्रे नारायण। हरे कृष्ण। सर्वं श्रीकृष्णार्पणमस्तु। देवी कवचस्तोत्रम्। ध्यानं सौवर्णाम्बुजमध्यकां त्रिनयनां सौदामिनी सन्निभां शङ्खं चक्रवराभयं च दधतीम् इन्दोः कलां बिभ्रतीं ग्रैवेयाङ्गदहारकुण्डलधराम् आखण्डलाद्यैस्तुतां ध्यायेद्विन्ध्यनिवासिनीं शशिमुखीं पार्श्वस्थपञ्चाननां। शङ्खं चक्रमथोद्धनुश्च दधतीं बिभ्रामिदां तर्जनीं वामे शक्तिमसिं शरान् कलयतीं तिर्यक्त्रिशूलं भुजैः सन्नद्धां विविधायुधैः परिवृतां मन्त्रीं कुमारी जनैः ध्यायेदिष्टवरप्रदां त्रिनयनां सिंहाधिरूढां शिवाम्। वाणीपतेर्वरविमोहितदुष्टदैत्यदर्पाहिदष्टमनुजारिकुलाहितानि तच्छृङ्गमध्यनडनेन विहन्यमाना रक्षां करोतु मम सा त्रिपुराधिवासा। शङ्खासि चापशरभिन्नकरां त्रिनेत्रां तिग्मेधरां शुकलया विलसत्किरीडां सिंहस्थितां ससुरसिद्धनुतां च दुर्गां दूर्वानिभां दुरितवर्गहरां नमामि। मार्कण्डेय उवाच यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुच्च महामुने। प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्डेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमादेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदा प्रोक्ता नवदुर्गाः प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्यगदोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः। न तेषां जायते किञ्चित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि। यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना ब्राह्मी हंससमारूढा
सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः कोपसमन्विताः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेडकं तोमरं चैव परशुं पाशमेव च कुन्दायुधं त्रिशूलं च शार्ङ्गायुधमनुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीत्थं देवानां च हिताय वै महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामैद्री आग्नेयामग्निदेवता दक्षिणे चैव वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी रक्षेदुदीच्यां कौबेरी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणी मे रक्षेत् अधस्ताद्वैष्णवी तथा एवं दशदिशो रक्षेत् चामुण्डा शववाहना जया मे जाग्रतः पादु विजया पादु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेत् उमामूर्धनि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद्यशस्विनी नेत्रयोश्चित्रघण्टा च यमघण्टा च नासिके शंखिनी चक्षुषोर्मध्ये श्रोत्रयोर्विन्ध्यवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां तु सरस्वती दन्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी खड्गदारुण्यभौ स्कन्धौ बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च नखान् शूलेश्वरी रक्षेत् कुक्षिं रक्षेन्नळेश्वरी स्तनौ रक्षेन्महालक्ष्मी मनःशोकविनाशिनी हृदयं ललितादेवी उदरं शूलधारिणी नाभिं च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा भूतनाथा च मेढ्रं मे गुदं महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्घे महाबला प्रोक्ता जानुमध्ये विनायकी उल्भयोर्नारसिंही च पादपृष्ठे मदौजसी पादाङ्गुली श्रीधरी च पादाद्धस्थलवासिनी नखान् दंष्ट्राकराळी च केशांश्चैवोर्ध्वकेशिनी रोमकूपाणि कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मांसान्यस्ति मेधांसि पार्वती आन्द्राणि कालरात्री तु पित्तं च मकुडेश्वरी पद्मावती पद्मकोशे कभे चूडामणिस्तथा ज्वालामुखी नखज्वालाम् अभेद्या सर्वसन्धिषु शुक्लं ब्रह्माणि मे रक्षेद् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मचारिणी प्राणापानौ तथा व्यानं समानोदानमेव च यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीं भार्यां रक्षतु भैरवी मार्गं क्षेमकरी रक्षेत् विजया सर्वदस्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदिच्छेत् शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्र हि गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं यं चिन्तयते कामं
तं तमाप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेक्षपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्ये चापराजितः जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूदा विस्फोटकादयः स्थावरं जङ्गमं चापि कृत्रिमं चापि यद्विषम् आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूजराः खेजराश्चैव जलजाश्चौपदेशिकाः सकजाः कुलजामाला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहपूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताळाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते ब्रह्मराक्षसवेताळाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मनोन्नतिर्भवेन्द्राज्ञः तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं तिष्ठेत् सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामायाप्रसादतः इति कवचम्. अर्गलास्तोत्रम्. ध्यानं. प्रकाशमध्यस्थितचित्स्वरूपां पराभये सन्दधतीं त्रिनेत्रां सिन्दूरवर्णाञ्जितकोमलां गीं मायामयीं तत्त्वमयीं नमामि. जय त्वं देवि चामुण्डे जय भूतापहारिणि जय सर्वगदे देवि कालरात्रि नमोऽस्तु ते. या त्वं प्रीतिविधौख्यादा सर्वदा सर्वकीर्तिता तस्य भेदा ह्यनन्दाश्च तन्माहात्म्यं शिवोदयं. या देवी स्तूयते नित्यं विबुधैर्वेदपारगैः सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती. जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते. मधुकैडभविद्रावि विधातृवरदे नमः. रूपं देहि जयं देहि यशो देहि द्विषो जहि. महिषासुरनिर्नाशविधातृवरदे नमः. रूपं देहि जयं देहि यशो देहि द्विषो जहि. वन्दितां घ्रियुगे देवि सर्वसौभाग्यदायिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि. धूम्रलोचनदर्पग्नि विधातृवरदे नमः. रूपं देहि जयं देहि यशो देहि द्विषो जहि. रक्तबीजवधे देवि चण्डमुण्डविनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि. अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि. नदेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि. स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनि रूपं देहि जयं देहि यशो देहि द्विषो जहि. चण्डिके सततं ये त्वाम् अर्चयन्तीह भक्तिदः रूपं देहि जयं देहि यशो देहि द्विषो जहि. देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि. विधेहि द्विषदां नाशं विधेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्विषो जहि. विधेहि द्विषदां नाशं विधेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्विषो जहि. विधेहि देवि कल्याणं विधेहि विपुलां श्रियं
रूपं देहि जयं देहि यशो देहि द्युषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं च मां कुरु रूपं देहि जयं देहि यशो देहि द्युषो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणदाय मे रूपं देहि जयं देहि यशो देहि द्युषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्युषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या त्वमम्बिके रूपं देहि जयं देहि यशो देहि द्युषो जहि हिमाचलसुतानाथ पूजिते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्युषो जहि सुरासुरशिरोरत्नदिघृष्टचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्युषो जहि इन्द्राणीपदि सद्भावपूजिते परमेश्वरि रूपं देहि जयं देहि यशो देहि द्युषो जहि देवी प्रचण्डदोर्दण्डदैत्यदर्पविनाशिनि रूपं देहि जयं देहि यशो देहि द्युषो जहि देवी भक्तजनोद्धामदत्तानन्दोदयेऽम्बिके रूपं देहि जयं देहि यशो देहि द्युषो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवां पुत्रान् देहि धनं देहि सर्वकामांश्च देहि मे रूपं देहि जयं देहि यशो देहि द्युषो जहि इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः चतुस्सप्तशतीसंख्यावरमाप्नोति सम्पदः इति अर्गलास्तोत्रम् कीलकस्तोत्रं ध्यानं शोणप्रभं सोमकलावदंसं पाणिस्फुरत्पञ्चशरेक्षुचापं प्राणप्रियं नौमि पिनाकपाणे कोणत्रयस्थं कुलदैवतं नः ऋषिरुवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयात् मन्त्राणामभिकीलकं सोऽभिक्षेममवाप्नोति सततं जपतत्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हर कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकार सः समाप्तिर्न च पुण्यस्य तां यथावन्नियन्त्रणाम् सोऽभिक्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यतैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधायैनां नित्यं जपति संस्फुटं ससिद्धः सगणः सोऽपि गन्धर्वो जायते वने न चैवाप्यडतस्तस्य भयं क्वापीह जायते नापमृत्युवशं याति मृदो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनिस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारम्भ्यमेव तत् शनिस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारम्भ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षस्तूयते स न किं जनैः इति कीलकस्तोत्रम् तान्त्रिकं रात्रिसूक्तम् विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो अतुलां तेजसः प्रभु ब्रह्मोवाच
त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा नित्या यानुच्चार्या विशेषतः त्वमेव सा त्वं सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमर्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगदोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं हि च सर्वस्य प्रकृतिस्त्वं हि सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीत्वमीश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिस्तथा तुष्टित्वं शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चाबिनी बाणभुषुण्डी परिघायुधा खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शेषसौम्येभ्यस्त्वतिसुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पादात्यो जगत् सोऽभिनिद्रावशं निदः कस्त्वां स्तोतुमिहेश्वरः विष्णुशरीरग्रहणम् अहमीशान एव च कारितास्ते यतोऽतस्तां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वयि उदारैर्देवि संस्तुता मोहयैतो दुराधर्षो असुरौ मधुकैडभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ इति तान्त्रिकं रात्रिसूक्तम्। ॐ नमश्चण्डिकायै। श्रीदेवी माहात्म्यं प्रथमचरितं प्रथमोऽध्यायः मधुकैडभवधवर्णनः। मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुकथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद्गदतो मम महामायानुभावेन यथा मन्वन्तराधिप स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिषेन्दरे पूर्वं चैत्रवंशसमुद्भव सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले। सूत उवाच तपस्यन्तं महात्मानं मार्कण्डेयं महामुनिं व्यासशिष्यो महातेज जैमिनिः पर्यपृच्छता तपस्यन्तं महात्मानं मार्कण्डेयं महामुनिं व्यासशिष्यो महातेज जैमिनिः पर्यपृच्छत। जैमिनिरुवाच मार्कण्डेय महाप्राज्ञः सर्वशास्त्रविशारद श्रोतुमिच्छाम्यशेषेण देवी माहात्म्यमुत्तमं तस्य पालयदः सम्यक् प्रजाः पुत्रानि वौरसान् बभूवुश्शत्रवो भूभाः कोला विध्वंसिनस्तथा तस्य तैरभवद्युद्धमधिप्रबलदण्डिनः न्यूनैरभिसतैर्युद्धे कोला विध्वंसिभिर्जितः ततः सुपुरमायातु निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे सतः ततो मृगया व्याजेन हृदस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामगहनं वनं स तत्राश्रममद्राक्षीत् द्विजवर्यसुमेधसः प्रशान्तश्वावदाकीर्णं मुनिशिक्षोपशोभितम् तस्थो कञ्चित् सकालं च मुनिना तेन सत्कृतः
इतश्चेदश्च विजनंस्तस्मिन् मुनिवराश्रमे सोऽचिन्तयद् तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृद्ध्यैः धर्मदः पाल्यते न वा न जानी सप्रधानो मे शूरहस्ती सदा मतः मम वैरिवशं याद कान् भोगानुपलप्स्यते ये ममानुगदा नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं देद्य कुर्वन्दन्यमहीभृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्जिदस्सोदिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे पश्यमेकं ददर्श स पृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः स शोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवजस्तस्य भूपदेः प्रणयोदितं प्रत्युवाच स तं वश्यः प्रश्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनः स्वजनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेत्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानाञ्च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ताः दुर्वृत्ताः किं नु मे सुताः राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सद्युज्य पितृस्नेहं धनलुब्धैर्निराकृतः पदि स्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस्तेष्व प्रीतिषु निष्ठुरम् मार्कण्डेय उवाच तदस्थो सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथाः काश्चिच्चक्रुदुर्वैश्यपार्थिवौ कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथाः काश्चिच्चक्रतुर्वैश्यपार्थिवौ राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वच्चित्ताय तदां विना मम त्वं गदराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निगृतः पुत्रैर्दारैर्भृत्यैस्तदोज्जितः स्वजनेन च संत्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेदन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग यादि चैवं पृथक् पृथक् दिवान्दाः प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रो प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं किं नु ते न हि केवलं यदो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत् तथोभयोः
ज्ञाने विसति पश्यैतान् पतङ्गां चावचञ्जुषु कणमोक्षादृतान्मोहात् पीड्यमानानभिक्षुधा मानुषा मनुजव्याघ्र साभिलाषास्सु तान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममदावर्ते मोहगर्ते निपातिताः महामायाप्रभावेण संसारस्थितिकारिणः तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैतत्तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं त्रैलोक्यं सचराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् काहि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज यत्प्रभावाच्च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्येकार्णवीकृते अस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभु तदा द्वावसुरौ घोरौ विख्यातौ मधुकैडभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ स नाभिकमले विष्णोस्थितो ब्रह्मा प्रजापति दृष्ट्वा दावसुरो चोग्रौ प्रसुप्तं जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभु। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सा त्वं सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगदोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं हि सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्री त्वमीश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तदा तुष्टिस्त्वं शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शेषा सौम्येभ्यस्त्वतिसुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्सृष्टा जगत्पादात्यो जगत् सोऽपि निद्रावशं निदः कस्त्वां स्तोतुमिहेश्वरः विष्णुश्शरीरग्रहणमहमीशान एव च कारितास्ते यतोत्तस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः सौरुद्धारैर्देवी संस्तुता मोहयैतौ दुराधर्षावसुरौ मधुकैडभौ सा त्वमित्थं प्रभावैः सौरुद्धारैर्देवी संस्तुता सा त्वमित्थं प्रभावैः सौरुद्धारैर्देवी संस्तुता मोहयैतौ दुराधर्षावसुरौ मधुकैडभौ प्रबोधञ्च जगत्स्वामी नीयतामच्युतो लघु बोधश्चक्रयतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय
निहन्तुं मधुकैडभौ नेत्रास्य नासिका बाहुहृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दन एकार्णवे हि शयनात् तदसद्ददृशे च तौ मधुकैडभौ दुरात्मानामतिवीर्यपराक्रमौ क्रोधरक्तेक्षणौ हन्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय तदस्ताभ्यां युयुधे भगवान् हरि पञ्चवर्षसहस्राणि बाहुप्रहरणो विभु तावप्यतिबलोन्मत्तौ महामायाविमोहितौ उक्तवन्तो वरोऽस्मत्तो व्रीयतामिति केशवं श्रीभगवानुवाच भवेदामद्य मे तुष्टो मम वद्यावुभावपि किमन्येन वरेणात्र एतावद्धि मृतं मया ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षण आवां जहि नयत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्ता भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवधवर्णनं नाम प्रथमोऽध्यायः। श्रीमहादेव्यै नमः।